हरे कृष्ण। चौराष्टकं। व्रजे प्रसीदं नवनीतचौरं गोपाङ्गनानां च दुकूलचौरम् अनेकजन्मार्जितपापचौरं चौराग्रगण्यं पुरुषं नमामि। श्रीराधिकाया हृदयस्य चौरं नवम्बुधस्यामलकान्तिचौरं पादश्रितानां च समस्तचौरं चौराग्रगण्यं पुरुषं नमामि। अकिञ्चनीकृत्य पदश्रितं य करोति भिक्षुं पतिगेहहीनं केनाप्यहो भीषणचौर ईदृक् दृष्टश्रुतो वा न जगत्त्रयेऽपि यदीयनामापि हरत्यशेषं गिरिप्रसारानपि पापरसिन् आश्चर्यरूपो ननु चौरयितृक् दृष्टश्रुतो वा न मया कदापि धनं च मानं च तदेन्द्रियाणि प्राणं च हृत्वा मम सर्वमेव पालायसे कुत्र दूतोऽद्यचौर त्वं भक्तिदाम्नासि माया निरुद्धम् चिनसि घोरं यमपाशबन्धं बीनसि भीमं भवपाशबन्धं सीनसि सर्वस्य समस्तबन्धं नैवात्मनो भक्तकृतं तु बन्धं मन्मानसे तामसरासि घोरे कारागृहे दुःखमाये निबद्ध लभस्वहे चौरहरे चिराय स्वचौर्यदोषोचितमेव दण्डं कारागृहवस सदा हृदये मदीये मद्भक्तिपाशदृढबन्धननिश्चलासन् त्वां कृष्ण हे प्रलयकोटिशतान्तरेऽपि सर्वस्वचौरहृदय न हि मोचयामि इति।